सवितुः प्रसवेस्मिनोर्बाहुभ्यां पुष्टो हस्ताभ्याम् आपोहिष्टामयो भुवस्तान ऊर्जे तथा तनमहेरणाय चचसे नो वः शिवगमो रसस्य भागयते हनः उशतीरिवमातरः तस्मा अहङ्गमामवो न्यायजिन्वत आपो जनयथा जनः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च त्र्यम्बकञ्जरिबाधमानः हस्तग्नो विश्वापयुना निविद्वान् कुमान् उवाग्मुसं परिपातु विश्वतः अवदत्य धनुष्वगुं सहस्राक्ष सते कुधे निषीर्य शल्यानामुकाशिमूर्णः सुमना भवानमस्त आयुधाय नातताय कृष्णवे उभाभ्यां मुदते नमो